अगर आप चाहते हैं कि आपका पुत्र सदा सुरक्षित रहे, बुरी शक्तियां उसके पास कभी ना आए और जीवन भर धन संपत्ति की कोई कमी ना हो, तो इस चमत्कारी हनुमान मंत्र को बस 2 मिनट सुनकर खुद चमत्कार देख लें भक्तों, क्योंकि इस कलयुग के जागृत देवता हनुमान जी का यह दिव्य मंत्र एक रहस्य है जिसे सुनते ही आपके पुत्र को ऐसा रक्षा कवच मिलेगा जो बुरी नजर, बाधाओं और गरीबी को हमेशा के लिए दूर करके तुरंत अमीर बनाएगा। भक्तों, हनुमान जी स्वयं कहते हैं कि जो भी सच्चे मन से इस मंत्र को सुनता है उसके पुत्र को तुरंत सुरक्षा और अपार धन की प्राप्ति होती है। इस मंत्र की महिमा अपार है, जिसने भी इस मंत्र को सुना उसका जीवन बदल गया। अगर आप चाहते हैं कि आपके पुत्र की रक्षा स्वयं हनुमान जी करें और उसे धन की कभी कमी न हो, तो हनुमान जी का ध्यान करते हुए अपनी रक्षा और अपने पुत्रों को सदैव सुरक्षित रखने के साथ साथ धन ऐश्वर्य से परिपूर्ण रखने और सभी मनोकामनाओं को पूर्ण करने की विनती हनुमान जी से करते हुए मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजनमनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभंजन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो। नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तंभनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्टमनोरथस्तम्भनाय प्रभञ्जन प्राणप्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ। नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्त जन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय भक्तजन्मनः कल्पना कल्पद्रुमायं दुष्ट मनोरथ स्तंभनाय प्रभंजन प्राण प्रियाय महाबल पराक्रमाय महाविपत्ति निवारणाय पुत्र पौत्र धन धन्यादि विधि संपत् प्रदाय रामदूताय स्वाहा। अगर आप भी इस मंत्र की शक्ति को देखना चाहते हैं तो इस चमत्कारी मंत्र को 11 से 108 दिन तक जरूर सुनें। वीडियो को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी बजाना न भूलें। धैर्य के साथ हनुमान जी पर भरोसा रखें, आपकी सभी मनोकामनाएं जल्द पूरी होगी भक्तों।